हरिः वो श्रीगुरुभ्यो नमः हरिः वो श्रीदत्तात्रेय अजपाजपस्तोत्रम् मूलाधारे वारिजपत्रे चतुरस्रम् वं शं शं सुविशालैः रक्तं वन्नं श्रीगणनाथं भगवतं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोस्मि स्वाधिष्ठानि शद्दलचक्रे तनुलिङ्गे बालां तावत् वर्णविशालैः सुविशालैः पीतं वर्णं वाग्पतिरूपं द्रुहिणं तं दत्तात्रेयं श्रीगुरुमूर्तिम् ृणतोस्मि नाभौ स्थाने पत्रदशाब्दे डह्रुवर्णे नीलं वन्नं निर्गुणरूपं निगमाद्यं लक्ष्मीकान्तं गरुडारूढं नरवीरम् दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि हृत्पद्मान्ते द्वादशपत्रे कठवन्नि शम्भो जीवविशेषं स्मरयन्तं सृष्टिस्थित्यन्तं कुर्वन्तं शिवशक्तिं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि कण्ठस्थाने पत्रविशुद्धे कमलान्ते चन्द्राकारी षोडशपत्रे स्वरवर्ण्य मायाधीशं जीवविशेषं निजमूर्तिं दतात्रियं श्रीगुरुमूर्तिम् प्रणतोऽस्मि आज्ञाचक्रे भ्रुकुटिस्थाने द्विदलान्ते हं क्षं बीजं ज्ञानमयं तं कुर्मूर्तिं विद्युद्वर्णं नन्दमयं तं निटिलाक्षम् दत्तात्रीयं श्रीगुरुमूर्तिं प्रणतोऽस्मि नित्यानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं सत्यमनन्तं भवरूपम् ब्रह्मापन्नम् नन्दमयं तं गुरूतिं दत्तात्रेयं श्रीगुरूतिं शान्ताकारिशेषायनं सुरवन्द्यं कान्तानाथं कोमलगात्रं कमलाक्षं चिन्त्यारत्नं चिघनरूपं द्विजराजं दत्तात्रियं श्रीगुरुमूर्तिं प्रणतोऽस्मि इति श्रीमच्छङ्कराचार्यविरचितम् अजपाजपस्तोत्रं सम्भू हरिः भो श्रीगुरुभ्यो नमः हरिः ॐ